नमो नमः प्रियाः श्रोतृवृन्दाः, नवीनान् विषयान् प्रसङ्गान् च समाश्रित्य पुनरेकवारम् आगतास्मि निधिः तिवारी कार्यक्रमस्य उद्घोषिका। श्रोतारः, यथोक्तं वर्तते यत् सितासीते तु यत् स्नानं माघमासि युधिष्ठिर न तेषां पुनरावृत्तिः कल्पकोटिशतैरपि। अर्थात् कुम्भसमये ये जनाः गंगा यमुना सरस्वती नदीनां संगमे पुण्यावगाहनं कुर्वन्तीति ततस्तावत् ते शतकल्पानि यावत् जन्मादियुते बन्धनचक्रे नैव प्रविशन्ति। एतावदस्ति महाकुम्भस्य माहात्म्यं, यद्धि सर्वविदितमेव अस्तीति। श्रोतारः, वयम् अग्रे सरामः। अधुना महाकुम्भस्य माहात्म्यसम्बद्धम् एकं वृत्तिविशेषं भवतां समेषां कृते प्रस्तूयते, तावत् श्रूयन्ताम्। अनादिकाले प्रवाहितायाः ज्ञानधारायाः क्रमे पवित्रे पुण्ये च भारतवर्षे प्रयागराजः आध्यात्मिकदृष्ट्या सांस्कृतिकदृष्ट्या च महत्वपूर्णं स्थानं भजते। प्रयागराजे अस्मिन् वर्षे महाकुम्भोत्सवः परिपाल्यते। महाकुम्भस्य पौराणिकदृष्ट्या माहात्म्यम् इह जगति प्रसिद्धमस्ति। पुराणेषु कथा एका निहितास्ति यत् सागरमन्थनावधौ अमृतकुम्भः बहिः समायातः। तावत् असुरेभ्यः अमृतकुम्भस्य रक्षणार्थं देवेभ्यः दायित्वं समर्पितम्। देवैः अमृतकलशः चतुर्षु हरिद्वार, प्रयाग, उज्जैन, नासिक स्थलेषु अन्तर्धत्ते। एतेष्वेव चतुर्षु स्थानेषु कुम्भस्य आयोजनं भवतीति। षण्णां वर्षाणाम् अनन्तरम् अर्धकुम्भस्य तथा च 12 वर्षाणाम् अनन्तरं महाकुम्भस्य पवित्रं मेलकम् आयोज्यते। अस्मिन् वर्षे 44,100 वर्षाणाम् अनन्तरं विशालस्य निखिल पुण्ययुतस्य महाकुम्भस्य अनुष्ठानम् उत्तरप्रदेशे तीर्थराजे प्रयागराजे आविष्क्रियते। यत्र पवित्रा पावनी पुण्यसलिला गंगा यमुना सरस्वती इत्येताः पुण्यनद्यः प्रवहन्ति। तावदुक्तमस्ति यत् 3 लोकेषु विख्यातं तीर्थं त्रैलोक्यपावनम् सर्वतीर्थमयं दिव्यं प्रयागं तीर्थनायकम्। त्रिवेणीं माधवं सोमं भारद्वाजं च वासुकीं वन्दे क्षयवतं शेषं प्रयागं तीर्थनायकम्। अस्मिन् शुभावसरे अनेके भक्ताः श्रद्धालवः साधवः ज्ञानपिपासवः च जनाः प्रयागम् आगत्य संगमतटे पवित्रावगाहनं कुर्वन्तीति। जनसम्मर्दम् अन्वीक्ष्य उत्तरप्रदेश प्रशासनेन सुदृढा व्यवस्था विहितास्ति। अत्रावधौ उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन केन्द्रीय सूचना प्रसारण राज्यमन्त्रिणा डॉक्टर एल मुरुगन इत्यनेन च आकाशवाण्याः कुम्भवाणी नामाख्यायाः वाहिन्याः शुभारम्भः कृतः। साम्प्रतं तीर्थयात्रिणः जनाः च महाकुम्भ सम्बद्धाः 10 निमेषात्मिकीयाः कुम्भवाणी वार्ताः सार्वजनिक सम्बोधन प्रणाल्याः माध्यमेन श्रोतुं शक्नुवन्ति। जगति प्रसिद्धे पवित्रे संगमे मोक्षार्थं भवन्तः सर्वे स्नानम् आचरन्तु इति। धन्यवादाः। प्रियाः श्रोतारः, महाकुम्भ वार्तायाः अनन्तरम् अधुना सुषमा कुमारी उपस्थितास्ति नैकाः समसामयिक वार्ताः समादाय। आयान्तु देशविदेशयोः घटनाक्रमान् अवधानेन शृणुमः वयम्। महाराष्ट्रीय प्रशासनेन स्विट्जरलैण्डस्य दावोस नगरे विश्व आर्थिक मञ्चस्य वार्षिकोपवेशने 15,00,000,070
कोट्यात्मकस्य 54 सन्धिज्ञापनं हस्ताक्षरितम्। नेताजी सुभाष चन्द्र बोसस्य 28-उत्तरैकशततमीयाः जयन्त्यावसरे पराक्रम दिवसः परिपालितः। केन्द्रीय अन्वेषणाभिकरणेन आर्जीकर दुष्कर्म हत्या प्रकरणे आरोपिणं सञ्जय रॉयं विरुध्य मृत्युदण्डस्य अभ्याचना कुर्वन् कोलकाता उच्च न्यायालये याचिका एका पञ्जीकारिता। महाराष्ट्रस्य जलगांव जनपदे पुष्पक एक्सप्रेस रेल यानस्य यात्रिणः अपर रेल यानस्य दुर्घटनाकारणात् 12 जनाः मृत्युमुपगताः। कर्मचारी भविष्यनिधि संघटनस्य सदस्यानां संख्या विगतवर्षादपेक्षया 14,63,000 वृद्धिमाप्नुता। भारतदेशेन कोलकातायाः एडन गार्डन खेल प्राङ्गणे प्रथम 20-20 क्रिकेट प्रतिस्पर्धायाम् इंग्लैंड देशं 7 धावनाङ्कैः पराभूतम्। प्रियमित्राणि, ज्ञानस्य उत वा अनुभवस्य धारा गुरुणा विना पूर्णतां नैव प्राप्नोति। गुरुः एव तत्साधनमस्ति यस्य माध्यमेन लब्धज्ञानं पुष्पितं पल्लवितं च भवति। अद्यस्माभिः साकं साक्षात्काराय उपस्थितो वर्तते राजस्थानस्थिते जयपुरे संस्कृतशिक्षाविभागे उपनिरीक्षकत्वेन कार्यरतः एषः विद्वान् डॉक्टर दुर्गाप्रसाद शर्म महाभागः। येन सह संवादं साधयति सुरेश चन्द्र शर्मा। आयान्तु ज्ञानप्रवाहे एतस्मिन् मिलित्वा अवगाहनं कुर्वन्तीति। त्रिवेणीं माधवं सोमं भरद्वाजं च वासुकिं वन्दे क्षैवटं शेषं प्रयागं तीर्थनायकम्। प्रियाः सुरवाणी समुपासकाः श्रोतारः, अतीव हर्षस्य विषयः यत् अद्य आकाशवाण्याम् अस्माभिः सह संवादाय विराजन्ते राजस्थान शासने संस्कृत शिक्षा विभागे उपनिरीक्षक पदासीनाः युव विद्वांसः डॉक्टर दुर्गा प्रसाद शर्म महोदयाः। शर्म महोदयानाम् अत्र हार्दिकम् अभिनन्दनं स्वागतम्। अत्राहमस्मि सुरेश चन्द्र शर्मा। अहमपि अत्रागत्य धन्योऽस्मि, अतितरां हर्षम् अनुभवामि। धन्यवादः। शर्म महोदयाः, यथा सर्वे जानन्ति यत् सम्प्रति प्रयागराजे त्रिवेणी संगम तीर्थे पूर्ण महाकुम्भः समायोज्यमानः। श्रोतारः ज्ञातुमिच्छन्ति यत् महाकुम्भस्य शास्त्रेषु महत्त्वं केन प्रकारेण ख्यापितम्। कृपया विशदीकृत्य ज्ञापयन्तु। पौराणिकम् आख्यानं वर्तते यत् देवानाम् असुराणां च परस्परं समुद्रमन्थनम् अभूत्। तदानीं धन्वन्तरी अमृतकुम्भम् आदाय प्रकटीभूतः। देवानां संकेतं प्राप्य इन्द्रस्य पुत्रो जयन्तः अमृतकुम्भं स्वीकृत्य ततः अधावत्। तं धावन्तं दृष्ट्वा दैत्याः अपि तस्य अनुधावनं कृतवन्तः। इत्थं 12 दिनानि पर्यन्तं तयोः देवदानवयोः मितः युद्धम् अभवत्। मन्यते यत् देवतानां दिनैकम् एव मानवानां 12 वर्षसमं भवति। अस्मिन् प्रचाल्यमाने युद्धे यत्र यत्र कुम्भात् अमृतबिन्दवः पतिताः तत्रैव कुम्भमेलापकः आयोज्यते। अमृतबिन्दवः प्रयागराजे, हरिद्वारे, उज्जयिन्यां, नासिके च पतिताः। अतः साम्प्रतं 4 स्थानेषु मेलापकाः लगन्ति। कुम्भस्नानेन पापानां नाशो भवति, मोक्षप्राप्तिश्च जायते। अयं मेलापकः सामाजिकसमरसतायाः प्रतीकभूतः वर्तते। मेलापके अस्मिन् देशेभ्यः विदेशेभ्यश्च नैके साधवः प्रतिष्ठिताः नागरिकाश्च स्नानाय आगच्छन्ति। पृथिव्याम् एतस्य कुम्भस्य महान् प्रभावः अस्ति। उक्तमपि पृथिव्यां कुम्भयोगस्य 4 भेदः उच्यते। चतुस्थले च पतनाद् सुधा कुम्भस्य भूतले, विष्णुद्वारे तीर्थराजे, अवन्त्यां गोदावरी तटे, सुधा बिन्दु विनिक्षेपात् कुम्भपर्वेति विश्रुतम्। नूनमेव कुम्भस्य यदि स्नानं तद् महन् महत्त्वं बिभर्ति। उक्तमपि प्रयागे स्नानमात्रेण सर्वपापैः प्रमुच्यते। विशेषतः कुम्भे पुण्यं यत्र देवाः सदा स्थिताः। बहु सम्यक्तया ख्यापितं भवद्भिः। मान्यवर्याः, सम्प्रति प्रश्नः यत् कुम्भ महोत्सवः प्रयागराजे, हरिद्वारे, नासिके, उज्जैन तीर्थे च समायोज्यते।
ज्योतिषीय गणनानुसारं कदा कुत्र कुम्भस्य आयोजनं भवति कृपया ज्ञापयन्तु। ज्योतिषदृष्ट्या कुम्भमेलापकस्य समयः बृहस्पतिगृहस्य सूर्यस्य च स्थित्या निर्धारितो भवति। वर्तमाने प्रयागतीर्थे प्रचलितः कुम्भः जनवरी मासस्य 13 दिनाङ्कतः समारब्धः। एतस्य सम्पूर्णता फरवरी मासस्य 26 दिनाङ्के भविष्यति। महाकुम्भ पर्व भारतस्य 4 तीर्थस्थानेषु समायोज्यते। हरिद्वारे प्रयागे च 6 वर्षेषु अर्धकुम्भस्य 12 वर्षेषु च पूर्णकुम्भस्य परम्परा अस्ति। इदं महापर्व 4 तीर्थस्थलेषु भिन्न भिन्न समयेषु तिथिषु वा आयोज्यते। प्रयागे कुम्भ महापर्व माघ मासे भवति। यथोक्तं मेष राशि गते जीवे मकरे चन्द्रभास्करौ अमावास्या तदा योगः कुम्भाख्य तीर्थनायके मकरे च दिवानाथे यजगे च बृहस्पतौ कुम्भ योगो भवेत् तत्र प्रयागे यति दुर्लभः। मेष राशौ सूर्यः कुम्भे च बृहस्पति भवेत् तदा सर्वोत्तमं कुम्भ पर्व आयोज्यते। पद्मिनी नायके मेषे कुम्भं राशि गतो गुरुः गंगाद्वारे भवेद् योगः कुम्भं नामा तदोत्तमः। एवमेव नासिके सिंह राशि गते सूर्ये सिंह रासौ बृहस्पतौ गोदावर्यां भवेत् कुम्भो जायते खलु मुक्तिदः। किंच मेष राशि गते सूर्ये सिंह रासौ बृहस्पतौ उज्जयिन्यां भवेत् कुम्भ सदा मुक्ति प्रदायकः। एवं रीत्या अस्माकं भारते चतुर्णां कुम्भानाम् आयोजनं भवति। इत्थं चतुर्णां तीर्थस्थलानां पर्वणः प्रेरणा अथर्ववेदस्य चतुरः कुम्भाश्चतुर्णां दधामि इति मन्त्रेण अस्माभिः प्राप्यते। महोदयाः, प्रयागराजे त्रिवेणी संगम तीर्थः यत्र पूर्ण कुम्भायोजनम्। अत्र त्रिवेणी संगम विषये शास्त्रेषु किं प्रतिपादितं वर्तते श्रोतारः ज्ञातुमिच्छन्ति। प्रयागे साम्प्रतं कुम्भस्य मेलापकः प्रचलितो अस्ति इति वयं जानीमः एव। मयोक्तं यत् 4 स्थानेषु कुम्भ महापर्व आयोज्यते। कुम्भस्य उत्पत्तिः अस्ति कुम्भयति अमृतेन पूरयति सकलं क्षुत्पिपासादि द्वन्द्वजातं निवर्तयति इति कुम्भः। प्रयागस्य महन् महत्त्वम् अस्ति यत् तत्र देवाः यज्ञं कुर्वन्ति स्म। अत एव प्रकृष्टो यज्ञो अभूत् यत्र तदेव यागः। गंगा यमुना सरस्वती इति नदीनाम् अत्र संगमः अस्ति। त्रिवेणी संगमस्य साक्षीभूते प्रयागे प्राचीन काले यज्ञादयो भवन्ति स्म। अत्रत्येन जलेन भारतस्य राज्ञाम् अभिषेकोऽपि भवति स्म। वाल्मीकि रामायणे एतस्य प्रयागस्य उल्लेखः मिलति यत् वनगमन काले श्रीरामः प्रयागे भरद्वाज मुनेः आश्रमम् अगच्छत्। प्रयागराजः सोमस्य वरुणस्य प्रजापतेश्च जन्मभूमिः अस्ति। अत्र ऋषि दुर्वासा ऋषि पन्नादयश्च ज्ञानं प्राप्तवन्तः। भगवान् ब्रह्मा अत्र एकं यज्ञम् अकरोत्। तस्मिन् यज्ञे शिवः यज्ञदेवता विष्णुश्च यजमानरूपे सम्मिलितौ अभवताम्। एतेः त्रयोः देवाः पृथिव्याः उपरि विद्यमानस्य पापस्य भारं निवारयितुम् एकं वृक्षम् उत्पादयामासु। सः वृक्षः साम्प्रतमपि अक्षयवट इति नाम्ना ख्यातः विद्यमानश्च वर्तते। नूनमेव प्रयागराजस्य महन् महत्त्वं साम्प्रतमपि उत्तरप्रदेशे स्थितः अयं प्रयागराजः वन्दनीयः वर्तते। कुम्भे स्नानस्य महन् महत्त्वं यत् अश्वमेघ सहस्राणि वाजपेयी शतानि च लक्ष प्रदक्षिणा भूमे कुम्भ स्नानेन तत्फलम्। अतः अवश्यमेव अस्माभिः कुम्भ स्नानं करणीयम्। कुम्भ स्नानेन पापानां नाशो भवति, पुण्यस्य प्राप्तिर्भवति इति निश्चप्रचम् उक्तमेव। मम कृते महाकुम्भ पर्व विषये आकाशवाणी पक्षतः स्वविचारान् प्रकटयितुम् अवसरो दत्तः। एतदर्थं धन्यवाद वचोभिः सह समेषां संस्कृतानुरागिणाम् आकाशवाण्याः कार्यकर्तॄणां च कृते आभारं प्रकटयामि।
शर्म महोदयाः अद्य कुम्भ महोत्सवस्य शास्त्रीय पक्षम् आधृत्य भवद्भिः ख्यापितैः आशीर्वचोभिः वयम् अनुगृहीताः धन्याः। आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। सुहृत् श्रोतारः, देशस्य विविधेषु भागेषु संस्कृतभाषायाः संवर्धनाय उत वा नैकाः योजनाः आदाय संस्कृतसम्बद्धाः नैके कार्यक्रमाः प्रचाल्यन्ते। तान् कार्यक्रमान् उपस्थापयति अस्माकं सहयोगी पुरुषोत्तम शर्मा। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य ज्योतिष विभागेन जनवरी मासस्य 22 दिने व्याख्यानमेकम् आयोजितम्। अस्मिन् व्याख्यानकार्यक्रमे प्रोफेसर वासुदेव शर्मणा वैषज्य ज्योतिष विषये सारगर्भितं व्याख्यानम् उपस्थापितम्। केन्द्रीय संस्कृत विश्वविद्यालयेन श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयेन च पाठ्यसामग्री लेखकानां कृते द्विदिवसीया राष्ट्रिय कार्यशाला समायोजिता। एषा कार्यशाला जनवरी मासस्य 24 दिने पूर्णा अभवत्। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयेन 10 दिवसीया राष्ट्रिया प्राकृत कार्यशाला समायोज्यते। इयं कार्यशाला जनवरी मासस्य 29 दिने पूर्णा भविष्यति। प्रियाः बालाः, भवन्तः सर्वे भारतस्य भविष्याधाराः वर्तन्ते। भवतामेव ज्ञानेन भावि सन्ततिः प्रेरणायुता भविष्यति। अस्तु तावत् भवतां ज्ञानाभिवर्धनाय जतिन शर्मणा प्रस्तूयते बाल्यवल्लरी प्रभागः। अयि भूबालाः, अद्य वयं चतुरः कच्छपः इतीमां कथां शृणुमः। एकदा एकस्मिन् वने एकः शृगालः आसीत्। तस्य अतीव बुभुक्षा आसीत्, यतः तस्य समीपे खादितुं किमपि नासीत्। सः खादितुं किमपि न प्राप्तवान्। तदा इतस्ततः अटन् सः एकं कच्छपं दृष्टवान्। सः तस्य समीपे तूष्णीं स्थित्वा झटिति तं गृहीतवान्। कच्छपः भीतः अभवत्, परन्तु शृगालः कच्छपं खादितुं न शक्तवान्, यतः तस्य कवचं कठिनमासीत्। तदा कच्छपः आत्मानं रक्षितुम् एकम् उपायं चिन्तितवान्। कच्छपः उक्तवान् यत् शृगाल, भवान् मां जले निमज्जयतु, तदा मम कवचं मृदु भविष्यति। तदनन्तरं भवान् मां खादितुं शक्नोति। स च शृगालः अतीव मूर्खः, अतः सः कच्छपस्य वचनं विश्वस्य तं सरोवरे क्षिप्तवान्। सरोवरे गत्वा कच्छपः ततः पलायितः। अनेन अवगम्यते यत् कष्टकाले अस्माभिः बुद्धेः उपयोगः कर्तव्यः। श्रोतृगणाः, प्रसिद्धकविना भारतेन्दु हरिश्चन्द्रेण उक्तमासीत् यत् निज भाषा उन्नति अहै सब उन्नति को मूल, अर्थात ततः परं भाषागत विविधतायाः ऐक्यभावं प्रदर्शयति अस्मदीयः सहयोगी दीपकः सोलंकी। बुद्धिमान व्यक्ति उचित समय पर ही बोलते हैं। हिंदी। स्थाने ही कृतीनां गिरः। संस्कृत। बुद्धिमान व्यक्ति उचित समय में नहीं बोल छन। नेपाली। समझदार लोको योग्य समय बोले छे। गुजराती। बुद्धिमान लोकेरा सठिक समये कथा बोले। बांग्ला। बुद्धिमान व्यक्ति योग्य वेळीस बोलते। मराठी। मित्र के प्रति हित बुद्धि रखना ही मित्रता है। हिंदी। हितकृत्वम ही मित्रता। संस्कृत। मित्र को प्रति हित बुद्धि राखनु नहीं मित्रता हो। नेपाली। मित्र प्रत्ये हित बुद्धि ज मित्रता कहवाय। गुजराती। बंधुत्व होलो बंधुर प्रति भालो उद्देश थाका। बांग्ला। मैत्री म्हणजे मित्राशी चांगले हेतू असणे। मराठी। श्रोतारः, अस्माभिः प्रस्तुतं कार्यक्रमस्य नवीनम् अङ्कं कथमासीत् तस्य कृते भवन्तः सर्वे स्वीयविचारान् कार्यक्रमसम्बद्धान् अस्माकम् ईमेल सङ्केते nsdsanskrit@gmail.com इत्यत्र सम्प्रेषयन्तु। तावत् मङ्गलं भूयात्। नमो नमः।